जहतो विष्णुपत्नी ओं महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो नीला प्रचोदयात्। ओं महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो नीला प्रचोदयात्। ओं सन्नो मित्रः शं वरुणः सन्नो भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुग्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि धन्वामहदो तद्वक्तारमहदो अवसु माम् अवसु वक्तारम्। ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः।